ହ୍ୟାଲୋ ଫ୍ରେଣ୍ଡସ୍, ଜୟ ଜଗନ୍ନାଥ। ମୁଁ ଭିଡ଼ିଓରେ ମା ମନ୍ଦିର ବିଜେ କେମିତି ହେଇଥିଲେ ଦେଖେଇଛି। ପ୍ରଥମେ ଦଧିନଉତି ବସିଥିଲା, ତାପରେ ମା ମନ୍ଦିର ବିଜେ କରିଥିଲେ। ମନ୍ଦିର ବିଜେ କରିବା ପୂର୍ବରୁ ମା ପହଣ୍ଡି ବିଜେ କରିକି ଆସିକି ସ୍ନାନ କରିଥିଲେ। ସ୍ନାନରେ ଆମେ ସମସ୍ତେ ମା'ଙ୍କୁ ସ୍ନାନ କରେଇଥିଲୁ। ଆପଣ ଫୁଲ୍ ଭିଡ଼ିଓକୁ ବି ଦେଖନ୍ତୁ, ମା କ'ଣ ମା'ଙ୍କର ସବୁ କ'ଣ ହେଇଥିଲା ଆଉ ଭିଡ଼ିଓଟି କେମିତି ଲାଗୁଛି ଆପଣ କମେଣ୍ଟ କରିବେ। କମେଣ୍ଟରେ ଜୟ ମା ବି ଲେଖିଦେବେ। शतं प्रदामि वरदं सदामि सरदं सत्यात्। ॐ भूर्भुवस्सः स्वच्छामि तं विप्रजाति पवित्राणि धारयस्तु द्रवेण दत्तभद्रां प्रणेः देवयन्तु स्वस्तमये उपप्रार्थयन्तु मृतहस्ता इन्द्रं वासुदेता। ॐ कुम्भशोधनम् ॐ निधिक्रमणाम्बा सर्पयस्य रुषय अनुष्ठाभिभिच्छन्दांसि वीरदेवता निगमावणिस्ता अभात महास्नानं। ॐ देहत्वं जथा जगः तस्माद्विरत्यय। ॐ कापादिवी प्रदेवासा सेनस्य बृहदा तस्मेन मुनयो कालिकायै पार्श्वस्तदेवीभ्यो नमः। वस्तुदकस्नानं समर्पयामि। तदन्ते सुदकस्नान। ॐ सन्नो देवी रविष्टया भवन्तु वेदये सञ्जो रविश्रवन्तुना। कालिकायै नमः, सुदकस्नानं समर्पयामि। तदन्ते सुदकस्नानं समर्पयामि। पञ्चमग्निस्नानं। ॐ दिवो शिवो तमो सरतस्य भागयते तस्य प्रियाय जन्नतापो यनयताचन। ॐ स्वदन्ते दध्नोदकस्नान दधिलोकस्नान। ॐ दधिग्रावणोकाष्णोरसस्य वागिनं श्राभिनं द्रवं प्राणाय सदाहारसे। भूतस्नान। भूतं वदे भुवाना पृथिव्याः पृथिव्या पृथिव्यातो देवः सुवर्णरथस्प्रजा चन्द्राहिरण्यै लक्ष्मी जातवेदो ममावह तामावह जातवेदो लक्ष्मीमदपगामिनीं यस्याहिरण्येयं नाम संपुरुषाः अस्य प्रभारतमत्याहस्ती श्रियं देवी मुखभूये श्रियं मादेवी विश्वता तास्वस्मिता हिरण्यप्राकारमत्र ज्वलन्ति तृप्ता तर्पयन्ते पद्मस्थिताः पद्मवर्णा त्वामिहोपं त्वये श्रियम्। ॐ चन्द्रापहासारससाचरन्तिं सन्नोदनोदश्चवतारं तां पद्मनेमि शरणं प्रपद्ये। अलक्ष्मीनाशयता सामनादिष्टामलक्ष्मीनाशयतामृणे आदिकन्दं महादेवी सदसा सदो नमः। ॐ पद्मानि पद्मपत्रे पद्माक्षी पद्मसम्भवे गणस्याक्षेदनन्दा भवात्मना। ॐ भूर्भुवस्सः ॐ नमो वेचितनं विज्ञान परिशिष्यदा आनन्दं वाङ्मये शैवं शुभभक्तं परस्या यज्ञाभ्यां पदवी धर्मे विशेषं सुरेण आवह समेभ्यः समुद्राभ्यदुष्टसन्निस्य नभिष्यन्ति दुःसा सप्तिकुम्भैन स्नानम्। ॐ इदं मापं प्रभावाद्यं च मलं च तथा यतो दाना समिप्राणेन तत्रन्ते स्नानम्। ॐ हिरण्यकर्णामहिणी शिवन्नरदस्त्रजां चन्द्रा हिरण्मयी लक्ष्मी जातवेदो ममाव हिरण्यप्राकारमत्रा ज्वलन्ति तृप्ता तर्पयन्ति स्वाమి होपं भविष्यम् चन्द्राप्रभासा यशसा।